अथ श्रीमूकपञ्चशती आर्याशतकम्। कारणपरचिद्रूपा काञ्चीपुरसीम्नि कामपीठगता काचन विहरति करुणा काश्मीरस्तबककोमलाङ्गलता कञ्चन काञ्चीतिलकं करधृतकोदण्डबाणसृणिपाशं कठिनस्तनभरनम्रं कैवल्यानन्दकन्दमवलम्बे चिन्तितफलपरिपोषणा चिन्तामणिरेव काञ्चीनिलया मे चिरतरसुचरितसुलभा चित्तं शिशिरयतु चित्सुखाधारा। कुटिलकचं कठिनकुचं कुन्दस्मितकान्तिकुङ्कुमच्छायं कुरुते विहृतिं काञ्च्यां कुलपर्वतसार्वभौमसर्वस्वं। पञ्चशरशास्त्रबोधना परमाचार्येण दृष्टिपातेन काञ्चीसीम्नि कुमारी काचन मोहयति कामजेतारम्। परया काञ्चीपुरया पर्वतपर्याय पीनकुचभरया परतन्त्रा वयमनया पङ्कजसब्रह्मचारिलोचनया। ऐश्वर्यमिन्दुमौलेः ऐकात्म्यप्रकृतिकाञ्चिमध्यगतम् ऐन्दवकिशोरशेखरम् ऐदं पर्यं च कास्ति निगमानाम्। श्रितकम्पासीमानं शिथिलितपरमशिवधैर्यमहिमानं कलये पाटलिमानं कञ्चन कञ्चुकितभुवनभूमानम्। आदृतकाञ्चीनिलयाम् आद्यामारूढयौवनाटोपाम् आगमवतंसकलिकाम् आनन्दाद्वैतकन्दलीं वन्दे। तुङ्गाभिरामकुचभर शृङ्गारितमाश्रयामि काञ्चिगतं गङ्गाधरपरतन्त्रं शृङ्गाराद्वैततन्त्रसिद्धान्तम्। काञ्चीरत्नविभूषां कामपि कन्दर्पसूतिकापाङ्गीं परमां कलामुपासे परशिववामाङ्कपीठिकासीनाम्। कम्पातीरचराणां करुणाकोरकितदृष्टिपातानां केळीवनं मनो मे केषाञ्चिद्भवतु चिद्विलासानाम्। आम्रतरुमूलवसतेः आदिमपुरुषस्य नयनपीयूषम् आरब्धयौवनोत्सवम् आम्नाय रहस्यमन्तरवलम्बे। अधिकाञ्चि परमयोगिभिः आदिमपरपीठसीम्नि दृश्येन अनुबद्धं मम मानसम् अरुणिमसर्वस्वसम्प्रदायेन। अङ्कितशङ्करदेहाम् अङ्कुरितोरोजकङ्कणाश्लेषैः अधिकाञ्चि नित्यतरुणीम् अद्राक्ष्यं काञ्चिदद्भुतां बालां। मधुरधनुषा महीधरजनुषा नन्दामि सुरभिबाणजुषा चिद्वपुषा काञ्चीपुरे केळिजुषा बन्धुजीवकान्तिमुषा। मधुरस्मितेन रमते मांसलकुचभारमन्दगमनेन मध्ये काञ्चि मनो मे मनसि च साम्राज्यगर्वबीजेन। धरणिमयीं तरणिमयीं पवनमयीं गगनदहनहोतृमयीम् अम्बुमयीम् इन्दुमयीम् अम्बामनुकम्पमादिमामीक्षे। लीनस्थितिमुनिहृदये ध्यानस्तिमितं तपस्यदुपकम्पं पीनस्तनभरमीडे मीनध्वजतन्त्रपरमतात्पर्यम्। श्वेतामन्धरहसिते। शाता मध्ये च वाङ्मनोतीता शीतालोचनपाते स्फीता कुचसीम्नि शाश्वती माता। पुरतः कदानुकरवै पुरवैरिविमर्धपुलकिताङ्गलतां पुनतीं काञ्चीदेशं पुष्पायुधवीर्यसरसपरिपाटीं। पुण्या कापि पुरन्ध्री पुङ्कितकन्दर्पसम्पदा वपुषा पुलिनचरीकम्पायाः पुरमथनं पुलकनिचुलितं कुरुते। तनिमाद्वैतवलग्नं तरुणारुणसम्प्रदायतनुलेखं तटसीमनिकम्पायाः तरुणिमसर्वस्वमाद्यमद्राक्षम्। पौष्टिककर्मविपाकं पौष्पशरं सविधस्सीम्निकम्पायाः अद्राक्षमात्तयौवनम् अभ्युदयं किञ्चिदर्धशशिमौलेः। संश्रितकाञ्चीदेशे सरसिजदौर्भाग्यजाग्रदुत्तंसे संविन्मये विलीये सारस्वतपुरुषकारसाम्राज्ये। मोदितमधुकरविशिखं स्वाधिमसमुदायसारकोदण्डम् आदृतकाञ्चीखेलनम् आदिममारुण्यभेदमाकलये। उररीकृतकाञ्चीपुराम् उपनिषदरविन्दकुहरमधुधाराम् उन्नम्रस्तनकलशीम् उत्सवलहरीमुपास्महे शम्भोः। येन शिशुदीर्घलोचनं येनः परिपन्थि सन्ततं भजताम् एकाम्रनाथजीवितम् एवं पददूरमेकमवलम्बे। स्मयमानमुखं काञ्चीम् अयमानं कमपि देवताभेदं दयमानं वीक्ष्य मुहुः वयमानन्दामृताम्बुधौ मग्नाः। कुतुकजुषि काञ्चीदेशे कुमुदतपोराशिपाकशेखरिते कुरुते मनोविहारं कुलगिरिपरिबृढ कुलैकमणिदीपे। वीक्षेमहि काञ्चीपुरे विपुलस्तनकलशगरिमपरवशितं विद्रुमसहचरदेहं विभ्रमसमवायसारसन्नाहं। कुरुविन्दगोत्रगात्रं कूलचरं कमपि नौमि कम्पायाः कूलङ्कषकुचकुम्भं कुसुमायुधवीर्यसारसंरम्भम्। कुट्मलितकुचकिशोरैः कुर्वाणैः काञ्चीदेशसौहार्दं कुङ्कुमशोणैर्निचितं कुशलपथं शम्भुसुकृतसम्भारैः। अङ्कितकचेन केनचित् अन्धं करणौषधेन कमलानाम् अन्तःपुरेण शम्भोः अलङ्क्रिया कापि कल्प्यते काञ्च्याम्। ऊरीकरोमि सन्ततम् ऊष्मलफालेन लालितं पुंसा उपकम्पमुचितखेलनम् उर्वीधरवंशसम्पदुन्मेषम्। अङ्कुरितस्तनकोरकम् अङ्कालङ्कारमेकचूतपतेः आलोके महि कोमलम् आगमसंल्लापसारयाथार्थ्यम्। पुञ्जितकरुणमुदञ्चित शिञ्जितमणिकाञ्चि किमपि काञ्चीपुरे मञ्जरितं मृदुलहासं। पिञ्जरतनुरुचि पिनाकिमूलधनम्। लोलहृदयोऽस्मि शम्भोः लोचनयुगलेन लेह्यमानायां लालितपरमशिवायां लावण्यामृततरङ्गमालायाम्। मधुकरसहचरचिकुरैः मदनागमसमयदीक्षितकटाक्षैः मण्डितकम्पातीरैः मङ्गलकन्दैर्ममास्तु सारूप्यम्। वदनारविन्दवक्षो वामाङ्कतटीवशं वदीभूता पुरुषत्रितये त्रेधा पुरन्ध्रिरूपा त्वमेव कामाक्षी। बाधाकरीं भवाब्धेः आधाराद्यम्बुजेषु विचरन्तीम् आधारीकृतकाञ्चीं बोधामृतवीचिमेव विमृशामः। कलयाम्यन्तः शशधर कलयाङ्कितमौलिममलचिद्वलयाम् अलयामागमपीठे निलयां वलयाङ्कसुन्दरीमम्बाम्। शर्वादिपरमसाधक गुर्वानीताय कामपीठजुषे सर्वाकृतये शोणिमा गर्वायास्मै समर्प्यते हृदयम्। समया सान्ध्यमयूखैः समया बुद्ध्या सदैव शीलितया उमया काञ्चीरतया न मया लभ्येत किन्नु तादात्म्यम्। जन्तोस्तव पदपूजन सन्तोषतरङ्गितस्य कामाक्षी बन्धो यदि भवति पुनः सिन्धोरम्भस्सु बम्भ्रमीति शिला। कुण्डलिकुमारिकुटिले चण्डिचराचरसवित्रि चामुण्डे गुणिनि गुहारिणि गुह्ये गुरुमूर्ते त्वां नमामि कामाक्षी। अभिधाकृतिर्भिधाकृतिः अचिदाकृतिरपि चिदाकृतिर्मातः अनहन्ता त्वमहन्ता भ्रमयसि कामाक्षि शाश्वती विश्वम्। शिव शिव पश्यन्ति समं श्रीकामाक्षी कटाक्षिताः पुरुषाः विपिनं भवनममित्रं मित्रं लोष्टं च युवतिबिम्बोष्ठम्। कामपरिपन्थि कामिनी कामेश्वरि कामपीठमध्यगते कामदुघा भवकमले कामकले कामकोटि कामाक्षी। मध्ये हृदयं मध्ये निटिलं मध्ये शिरोऽपि वास्तव्यां चण्डकरशक्रकार्मुक चन्द्रसमाभां नमामि कामाक्षीम्। अधिकाञ्चिकेलिलोलैः अखिलागमयन्त्रतन्त्रमन्त्रमयैः अतिशीतं मम मानसम् असमशरद्रोहि जीवनोपायैः। नन्दति मम हृदि काञ्चन मन्दिरयन्ती निरन्तरं काञ्चीम् इन्दुरविमण्डलकुचा बिन्दुवियन्नादपरिणता तरुणी। शम्पालता सवर्णं सम्पादयितुं भवज्वरचिकित्सां लिम्पामि मनसि किञ्चन कम्पातटरोहि सिद्धभैषज्यम्। अनुमितकुचकाठिन्याम् अधिवक्षः पीठमङ्गजन्मरिपोः आनन्ददां भजेताम् आनङ्गब्रह्मतत्त्वबोधसिराम्। ऐक्षिषिपाशाङ्कुशधरहस्तान्तं विस्मयार्हवृत्तान्तम् अधिकाञ्चिनिगमवाचां सिद्धान्तं शूलपाणिशुद्धान्तम् आहितविलासभङ्गीम् आब्रह्मस्तम्भशिल्पकल्पनया आश्रितकाञ्चीमतुलाम् आद्यां विस्फूर्तिमाद्रिये विद्याम् मूकोऽपि जटिलदुर्गते शोकोऽपि स्मरति यः क्षणं भवतीम् एको भवति स जन्तुः लोकोत्तरकीर्तिरेव कामाक्षी। पञ्चदशवर्णरूपं कञ्चनकाञ्चीविहारधौरेयं पञ्चशरीयं शम्भोः वञ्चनवैदग्ध्यमूलमवलम्बे। परिणतिमतीं चतुर्धा पदवीं सुधियां समेत्य सौषुम्नीं पञ्चाशदर्णकल्पित पदशिल्पां त्वां नमामि कामाक्षी। आधिक्षन्मम गुरुराड् आधिक्षान्ताक्षरात्मिकां विद्यां स्वादिष्ठचापदण्डां नेदिष्टामेव कामपीठगताम्। तुष्यामि हर्षितस्मरशासनया काञ्चीपुरकृतासनया स्वासनया सकलजगत् भासनया कलितशम्बरासनया। प्रेमवती कम्पायां स्थेमवती यतिमनस्सु भूमवती सामवती नित्यगिरां सोमवती शिरसि भाति हैमवती। कौतुकिना कम्पायां कौसुमचापेन कीलितेनान्तः कुलदैवतेन महता कुट्मलमुद्रां धुनोतु नः प्रतिभा। केनापि मिलद्देहा यूना स्वाहा सहायतिलकेन सहकारमूलदेशे संविद्रूपा कुटुम्बिनी रमते। कुसुमशरगर्वसम्पत् कोशगृहं भाति काञ्चिदेशगतं स्थापितमस्मिन् कथमपि गोपितमन्तर्मया मनोरत्नम्। दग्धषडध्वारण्यं दरदलितकुसुम्भसम्भृतारुण्यं कलयेनवतारुण्यं कम्पातटसीम्नि किमपि कारुण्यम्। अधिकाञ्चिवर्धमानाम् अतुलां करवाणिपारणामक्ष्णोः आनन्दपाकभेदाम् अरुणिमपरिणामगर्वपल्लविताम्। बाणसृणिपाशकार्मुका पाणिममुं कमपि कामपीठगतं येणधरकोणचूडं शोणिमपरिपाकभेदमाकलये। किं वा फलति ममान्यैः बिम्बाधरचुम्बिमन्दहासमुखी सम्बाधकरी तमसाम् अम्बा जागर्ति मनसि कामाक्षी। मञ्चे सदाशिवमये परशिवमयललितपौष्पपर्यङ्के अधिचक्रमध्यमास्ते कामाक्षी नाम किमपि मम भाग्यम्। रक्ष्योऽस्मि कामपीठी लासिकया घनकृपाम्बुराशिकया श्रुतियुवतिकुन्तलीमणिमालिकया तुहिनशैलबालिकया। लीये पुरहरजाये। माये तव तरुणपल्लवच्छाये चरणे चन्द्राभरणे काञ्चीशरणे नतार्तिसंहरणे। मूर्तिमतिमुक्तिबीजे मूर्ध्नि स्तबकितचकोरसाम्राज्ये मोदितकम्पाकूले मुहुर्मुहुर्मनसि मुमुदिशास्माकम्। वेदमयीं नादमयीं बिन्दुमयीं परपदोद्यदिन्दुमयीं मन्त्रमयीं तन्त्रमयीं प्रकृतिमयीं नौमि विश्वविकृतिमयीं। पुरमथनपुण्यकोटि पुञ्चितकविलोकसूक्तिरसधाटी मनसि मम कामकोटि विहरतु करुणा विपाकपरिपाटी। कुटिलं चटुलं पृथुलं मृदुलं कचनयनजघनचरणेषु अवलोकितमवलम्बितम् अधिकं पातटममेयमस्माभिः। प्रत्यङ्मुख्या दृष्ट्या प्रसाददीपाङ्कुरेण कामाक्ष्याः पश्यामि निस्तुलमहो पचीलिमं किमपि परशिवोल्लासम्। विध्ये विधातृविषये कात्यायनि काळिकामकोटिकले भारति भैरवि भद्रे शाकिनि शाम्भवि शिवे स्तुवे भवतीम्। मालिनि महेशचालिनि काञ्चीखेलिनि विपक्षकालिनि ते शूलिनि विद्रुमशालिनि सुरजनपालिनि कपालिनि नमोऽस्तु। देशिक इति किं शङ्के तत्तादृक्तवनु तरुणिमोन्मेषः। कामाक्षि शूलपाणेः कामागमसमय यज्ञदीक्षायाम्। वेतण्डकुम्भडम्बरा वैतण्डिककुचभरार्तमध्याय कुङ्कुमरुचे नमस्यां शङ्करनयनामृताय रचयामः। अधिकाञ्चितमणिकाञ्चन काञ्चीमधिकाञ्चि काञ्चिदद्राक्षम् अवनतजनानुकम्पाम् अनुकम्पाकूलमस्मदनुकूलाम्। परिचितकम्पातीरं पर्वतराजन्यसुकृतसन्नाहं परगुरुकृपया वीक्षे परमशिवोत्सङ्गमङ्गलाभरणम्। दग्धमदनस्य शम्भोः प्रथीयसीं ब्रह्मचर्यवैदग्धीं तव देवि तरुणिमश्री चतुरिमपाको न चक्षमे मातः। मदजलतमालपत्रा वसनितपत्राकराधृतखनेत्रा विहरति पुलिन्दयोषा गुञ्जाभूषा फणीन्द्रकृतवेषा। अङ्के शुकिनी गीते कौतुकिनी परिसरे च गायकिनी जयसि सविधेम्ब भैरव मण्डलिनी श्रवसि शङ्खकुण्डलिनी। प्रणतजनतापवर्गा कृतबहुसर्गा ससिंहसंसर्गा कामाक्षि मुदितभर्गा हतरिपुवर्गा त्वमेव सा दुर्गा। श्रवणचलद्वे तण्डा समरोद्दण्डा धुतासुरशिखण्डा देवि कलितान्त्रषण्डा धृतनरमुण्डा त्वमेव चामुण्डा। उर्वीधरेन्द्रकन्ये दर्वीभरितेत भक्तपूरेण गुर्वीमकिञ्चनार्तिं खर्वीकुरुषे त्वमेव कामाक्षी। ताडितरिपुपरिपीडना भयहरण निपुणहलमुसला क्रोडपतिभीषणमुखी क्रीडसि जगति त्वमेव कामाक्षी। स्मरमथनवर्णलोला मन्मथहेलाविलासमणिशाला कनकरुचिचौर्यशीला त्वमम्ब बाला कराब्जधृतमाला। विमलपटी कमलकुटी पुस्तकरुद्राक्षशस्तहस्तपुटी कामाक्षि पक्ष्मलाक्षी कलितविपञ्ची विभासि वैरिञ्ची। कुङ्कुमरुचिपिङ्गमसृक् पङ्किलमुण्डाळिमण्डितं मातः जयति तव रूपधेयं जपपटपुस्तकवराभयकराब्जं। कनकमणिकलितभूषां कालायसकलहशीलकान्तिकलां कामाक्षि शीलये त्वां कपालशूलाभिरामकरकमलां। लोहितिमपुञ्जमध्ये मोहितभुवने मुदा निरीक्षन्ते वदनं तव कुचयुगलं काञ्चीसीमाञ्च केऽपि कामाक्षी। जलधिद्विगुणितहुतपः दिशादिनेश्वर कलाश्विनेयदलैः नളിनैर्महेशि गच्छसि सर्वोत्तरकरकमलदलममलम्। सत्कृतदेशिकचरणाः सबीजनिर्बीजयोगनिःश्रेण्या अपवर्गसौधवलभीम् आरोहन्त्यम्ब केऽपि तव कृपया। अन्तरपि बहिरपि त्वं जन्तुततेरन्तकान्तकृदहन्ते चिन्तितसन्तानवतां सन्ततमपि तन्तनीषिमहिमानम्। कलमञ्जुलवागनुमित गलपञ्जरगतशुकग्रहौत्कण्ठ्यात् अम्बरदनाम्बरं ते बिम्बफलं शम्बरारिणान्यस्तम्। जय जय जगदम्ब शिवे जय जय कामाक्षि जय जयाद्रिसुते जय जय महेशदयिते जय जय चिद्गगनकौमुदीधारे। आर्याशतकं भक्त्या पठताम् आर्याकटाक्षेण निस्सरति वदनकमलात् वाणी पीयूषधोरणी दिव्या। इति श्री आर्याशतकं सम्पूर्णम्। सर्वं श्रीकामाक्षी चरणमर्पणमस्तु। सर्वं श्रीकामाक्षी अर्पणमस्तु। सर्वं श्रीजगदम्बार्पणमस्तु। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवी माहेश्वरी नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व परमेश्वरी। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्ष रक्ष जगदाम्बिके। सर्वं श्रीकामाक्षि चरणमर्पणमस्तु। लोकाः समस्ता सुखिनो भवन्तु। ॐ तत्सत्।